शिवाय श्रीशिवस्तोत्रं नमस्तुभ्यं भगवते शङ्कराय महात्मने जगदुत्पत्तिविनाशाणां हेतवे मोक्षहेतवे सर्वदेवाधिदेवाय पार्वतीपतये नमः ऋषियोगिमुनीन्द्राणाम् त्वमेव परमागतिः ब्रह्माण्डगोलके देव दयालूनां त्वमग्रणिः अत एवलङ् पीतं त्वया हालाहलं विषं महादेव चन्द्रालङ्कृतमस्तक परमेश्वर मां पाहि भयं वारय वारय सर्वपापं प्रशमय सर्वतापं निवारय दुःखं हर हराशेषं मृत्युं विद्रावय द्रुतं स्तुतिं कर्तु न मे शक्तिस्तव वागत्य गोचर देहि सत्सङ्गतिं भगिन् निश्चलं त्वयि शङ्कर सर्वारिष्टं परिहर सर्वशत्रुर्विनाशय दारिद्रं धर सर्वेश सर्वान् कामान् प्रपूरय मुखे नाम दृशरूपं हृदये त्वत्पदाम्बुजं ममास्तु ते नमः साम्ब प्रसन्नो भव सर्वदा त्वदर्चनविधिं जाने न भक्ति स्त्वयि मे हृदि अथाप्यनुग्रहाणीश दे केवलं ययोद्धरा